ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य षोडशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति तत्र सूत्रे सपक्षः इत्यादीनां प्रयोगाणां सिद्ध्यर्थं दीक्षितेन उक्ता या काचित् अन्या युक्तिः सा युक्तिः पठिता। तत्र सः शब्दमादाय तस्य स्थाने स इति आदेशं विधाय वोपसर्जनस्य इत्यनेनापि सपक्षः इत्यादीनि रूपाणि भवितुम् अर्हन्ति। योगविभागस्य पक्षस्तु पूर्वं काशिकाकारमतं पुरस्कृत्य उक्तः एव। ततश्च अग्रिमं सूत्रम् अस्माभिः पठितं ज्योतिर्जनपदरात्रिनाभिनामगोत्ररूपस्थानवर्णवयोवचनबन्धुषु इति। तस्य सूत्रस्य सर्वाणि अपि उदाहरणानि दृष्टानि। सर्वेषु अपि उदाहरणेषु समान इति शब्दस्य स्थाने स इति भावः दृष्टः। ततश्च चरणे ब्रह्मचारिणी इति तत्र सूत्रं पठितं। तत्र चरणशब्दस्य अर्थः दृष्टः, ब्रह्मचारी इति शब्दस्य इति पदस्य अर्थः दृष्टः, तस्य उदाहरणानि च साधितानि। तदनन्तरं वस्तुतः गतसूत्रस्य चरणे ब्रह्मचारिणी इत्यस्य सूत्रस्य एकमेव उदाहरणं सम्भवति, स ब्रह्मचारी इति, तच्च उदाहरणं साधितं। ततश्च अस्माभिः सूत्रं तत्र आरब्धं वर्तते तीर्थे ये इति, एवं खलु। तस्य च तत्र पदच्छेदः एतावता कृतः वर्तते। तस्य सूत्रार्थादिकस्य सर्वस्यापि विचारः अग्रे इदानीं कर्तव्यः अस्ति। तत्र तीर्थे ये इति यत् सूत्रं, तस्मिन् सूत्रे तीर्थेति सप्तम्यन्तम् इत्युक्तं, ये इत्यपि सप्तम्यन्तम् इत्युक्तं। तत्र व्याख्यात्रा उक्तं यशब्दात् अकारान्तात् सप्तमी एकवचनम् अस्तु। अग्रे इतः अग्रे किं कथयन् अस्ति इति चेत् अकारो न विवक्षितः इति। नाम य इति व्यञ्जनात् परः यः अ इति वर्णः वर्तते सः अ इति वर्णः न विवक्षितः। य इति व्यञ्जनम् एव केवलम् अत्र विवक्षितं। ततः प्रत्ययः इति विशेष्यम् अध्याहार्यम् इति कथयति। प्रत्ययः इत्यस्य विशेष्यस्य तत्र अध्याहारः कर्तव्यः। तेन किं? तेन प्रत्ययः विशेष्यम् उपस्थितं भवति। अपि च कीदृशं प्रत्ययम् इति चेत् य इति रूपं प्रत्ययम् इति तस्य विशेषणधर्मः अस्माकं सविधे सूत्रे अस्ति एव। अतः विशेष्यविशेषणयोः लब्धयोः तत्र यस्मिन् विधिस्तदा क्षन्तव्यः आदौ तु एतद् येन विधिस्तदन्तस्य इत्यनेन तदन्तविधिः सम्प्राप्तः, परन्तु तस्य तदन्तविधेः बाधः यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनया परिभाषया अथवा इत्यनेन न्यायेन क्रियते। अतः तदादिविधिः अत्र भवति। तदादिविधिश्च अस्माकं परिचितः अस्ति एव। वयं तं तदादिविधिं येन विधिस्तदन्तस्य इति सूत्रादारभ्य एतेधत्यूट्सु इत्यत्र वान्तो यि प्रत्यये इत्यत्र एतादृशेषु तत्र विभिन्नेषु स्थलेषु शृण्वन्तः अत्र यावत् प्राप्ताः स्मः।
अतः तदादिविधिविषये मया वक्तव्यमिति नास्ति, भवताम् अत्र स्पष्टता अस्ति। अस्तु, तर्हि तदन्तविधिं प्रपाद्य तदादिविधिः यदा प्रवृत्तः तदा अत्र सूत्रार्थः इत्थं भवति। तदाह किमाह यादौ प्रत्यये इति मूले सूत्रार्थं पश्यन्तु। यादौ प्रत्यये विवक्षितः इत्येव इति। यादौ नाम यकारादौ प्रत्यये परतः किं नैव यादौ प्रत्यये विवक्षिते, यादौ प्रत्यये परतः इति अर्थः न क्रियमाणः अस्ति, अत्र अवधानं कुर्वन्तु। यादौ प्रत्यये इति अर्थः क्रियते। सम्पूर्णं सूत्रार्थं पश्यन्तु। तीर्थे उत्तरपदे नाम उत्तरपदं यदा तीर्थ इति भवति, समीचीनं, यादौ प्रत्यये विवक्षिते नाम यकारादिः प्रत्ययः यदा विवक्षितः भवति, कदा, तदेव निष्पन्नात् तीर्थान्तात् समस्तपदात्। तत्सर्वं कथं तद् उदाहरणसिद्धिवेलायां विषयः स्फुटीभविष्यति। तर्हि उत्तरपदत्वेन तीर्थ इति शब्दः अपेक्षितः। अपि च तीर्थान्तात् यादौ नाम यकारादिः प्रत्ययः तत्र विवक्षितः वर्तते कस्मिंश्चित् अर्थविशेषे। कः सः अर्थः इति तु अनुपदमेव स्पष्टं भविष्यति। अग्रे मूले सूत्रार्थे किमुक्तं, समानस्य सः स्यात् नाम समान इति शब्दस्य स्थाने स इति आदेशः भवति इति सूत्रस्य अर्थः। एवम् अत्र इदम् अवधानं कर्तव्यं, नाम उत्तरपदत्वेन तीर्थ इत्येव तिष्ठति, पूर्वपदत्वेन तु समान इत्येव भविष्यति। यतः समानशब्दस्य स्थाने स इति आदेशः एतस्य कार्यस्य एतस्य सूत्रस्य मुख्यं कार्यं। परन्तु यकारादौ प्रत्यये विवक्षिते नाम तादृशः प्रत्ययः यः यकारादिः भवति तत् प्रत्ययविवक्षायां तत्प्रत्ययविधानविवक्षायाम् इदं कार्यं भवति इति। अस्तु, अग्रे व्याख्यातारं पश्यामः किं कथयति। नात्र यत् प्रत्ययान्ते तीर्थशब्दे परे इति व्याख्यातुं शक्यते इति। नाम तीर्थे ये इति तत्र नाम तीर्थप्रत्ययान्ते न यप्रत्ययान्ते तीर्थशब्दे परे एवं रीत्यापि व्याख्यानं कर्तुं शक्यते खलु, न वा? य इति कश्चन प्रत्ययः कीदृशः प्रत्ययः? य-रूपप्रत्ययः। अतः तत्र विशेष्य विशेषणयोः लब्धे तदन्तविधिः भवतु। अतः तदन्तविधिसम्पन्नः यकारान्तः यः प्रत्ययः सः तीर्थ इत्यनेन सह अन्वयं भजताम्। ततः तीर्थान्ते नाम यत्प्रत्ययान्ते तीर्थशब्दे परे इत्यपि अत्र व्याख्यानं सम्भवति खलु, एवं रीत्यापि सूत्रार्थः सम्भवति खलु इति चेत् तत्र उच्यते नात्र यप्रत्ययान्ते तीर्थशब्दे परे इति व्याख्यातुं शक्यते। नाम एतादृशं व्याख्यानं यदि सम्भवेत् इति यदि दृश्यमानम् अस्ति, भासमानम् अस्ति, परन्तु तथा अत्र व्याख्यातुं न शक्यते। कुतः? अग्रे कथयति, समानतीर्थे वासी इति समानतीर्थशब्दात् कृतसमासादेव यप्रत्ययविधानात् इति। अस्माभिः अत्र प्रयोगः साधनीयः अस्ति इदानीमेव, सतीर्थ्यः इति। तत्र समानतीर्थे वासी इति किञ्चन सूत्रम्। तेन सूत्रेण कृतसमासान्तादेव यत् इति प्रत्ययः विधीयते इति तत्र विशेषः अस्ति। समानतीर्थे वासी इति यत् सूत्रम् अग्रे पठनीयम् अस्ति अस्माभिः तद्धितेषु, येन
तत्र प्रत्ययः क्रियते तस्य एकवारं सामान्येन सूत्रार्थः अवश्यम् अस्माभिः आलोचनीयः, द्रष्टव्यः। समीचीनं। तत्र समानतीर्थशब्दात्, कस्मात् शब्दात्? समानतीर्थ इति शब्दात् सप्तम्यर्थात् वासि इत्यस्मिन् अर्थे, कस्मिन् अर्थे? वासि, यत् इति प्रत्ययः भवति इति तेन उच्यते। तर्हि एषः यत् इति प्रत्ययः समानतीर्थे वासि इत्यनेन सूत्रेण यः उक्तः वर्तते सः समासान्तादेव उक्तः वर्तते, एवं खलु? अतः तद् कथयति, नाम समानतीर्थे वासि इति समानतीर्थशब्दात् कृतसमासात् एव इति। वासि इति तद्धितार्थे इति कृतसमासादेव इति पादटिप्पण्यां लिखति सम्पादकः। कृतसमासादेव इत्यादौ क्वचित् तद्धितार्थ इति पाठः पठितः। अस्तु, भवतु नाम सः पाठः भवतु नाम वयम् अत्र यः पाठः अस्ति अस्माकं सविधे तं पाठमादाय समन्वयनं कुर्मः। किमुच्यते? समानतीर्थशब्दात् कृतसमासान्तात् एव वासि इति तद्धितार्थे यत्प्रत्ययविधानात्, नाम कृतसमासान्तात् अत्र यत्प्रत्ययस्य विधानं कृतं वर्तते। अतः केन? समानतीर्थे वासि इति। तर्हि समानतीर्थे वासि इत्यनेन सूत्रेण सह अस्य सूत्रस्य सम्बन्धः वर्तते इति तु स्पष्टतया ज्ञायते। कस्य सूत्रस्य? तीर्थे ये इत्यस्य सूत्रस्य। तीर्थे ये इति किं करोति सूत्रं? समान इति शब्दस्य स इति आदेशं करोति। तर्हि ततः समानतीर्थ इति शब्दः वर्तते, तेन तद्धितप्रत्ययः यः क्रियते सः यत् य इति प्रत्ययः तेन विधीयते, यत् प्रत्ययः विधीयते, य इति अवशिष्यते, तेन समासान्तात् उच्यते, एवं खलु? अतः समासान्तात् य प्रत्ययः तेन उच्यते। अतः तेन ज्ञायते यत् अत्र तत् नाम यकारप्रत्ययान्ते तीर्थशब्दे परतः इति सूत्रार्थः कर्तुं न शक्यते। यद्यपि तथा कृते सत्यपि सतीर्थ्य इति प्रयोगः सिद्ध्येत कदाचित्, परन्तु यत् प्रत्ययः यः उक्तः वर्तते समानतीर्थे वासि इत्यनेन सः कृतसमासान्तात् एव तीर्थान्तात् शब्दात् उक्तः वर्तते इति स्मर्तव्यम्। अतः अत्र यत्प्रत्ययान्ते तीर्थशब्दे परतः इति व्याख्यानं न युज्यते, तथा अत्र व्याख्यातुं न शक्नुमः इति अभिप्रायः। अग्रे कथयति, स च यप्रत्ययः अन्तरङ्गे सभावे कृते एव भवति इति। नाम अन्तरङ्गे सभावे कृते एव भवति, नाम तत्र यत्प्रत्ययः आदौ भवतु वा अथवा तत्र सभावः आदौ भवतु वा इति चेत् तत्र उच्यते अन्तरङ्गत्वात् आदौ सभावः भवति, सभावे कृते सति, नाम सभावनम् अथवा स इति आदेशानन्तरम् एव सः तत्र यप्रत्ययस्य तत्र प्रवृत्तिः भवति इति। कुतः? असिद्धं बहिरङ्गम् अन्तरङ्गत्वात्, असिद्धं बहिरङ्गम् अन्तरङ्गे शास्त्रे कर्तव्ये बहिरङ्गम् असिद्धं भवति। अतः आदौ अत्र अन्तरङ्गशास्त्रस्य प्रवृत्तिः भवति। अन्तरङ्गशास्त्रं किम्? अन्तरङ्गशास्त्रं वर्तते तीर्थे ये, अतः तस्य प्रवृत्त्या आदौ अत्र सभावः भवति, सभावानन्तरं तत्र य इति प्रत्ययः भवति इति। अग्रे किं कथयन्नस्ति? समर्थानां प्रथमाद्वा इति सूत्रेण परिनिष्ठितादेव तद्धितोत्पत्तेर्वक्ष्यमाणत्वात् अग्रे वक्ष्यते। एतत् प्रकरणानन्तरमेव तद्धितप्रकरणे वक्ष्यते किं? समर्थानां प्रथमाद्वा इति। तर्हि तेन सूत्रेण परिनिष्ठितादेव, नाम परिनिष्ठितात् नाम कृतसन्धिकार्यात् एव तद्धितोत्पत्तेः, नाम तद्धितोत्पत्तिः कर्तव्या यदि, तर्हि परिनिष्ठितत्वात्
परत्वं कस्यचित् प्रातिपदिकस्य अपेक्षितं। तत्र सन्ध्यादिकार्याणि यानि वर्तन्ते तानि पूर्वमेव सम्पन्नानि स्युः। सन्धिकार्यं वा समासकार्यं वा अथवा यत्किमपि कार्यं नाम तत्र तद्धितोत्पत्तेः परं तत्र अन्यत् कार्यं नावशिष्टं स्यात्। अन्यत् कार्यं नाम याः अस्माकं समासादिवृत्तयः सन्ति, समासादिवृत्तिसम्बन्धिकार्यं वा सन्धिकार्यं वा तत्कार्यं आदौ सम्पन्नं भवतु, ततः परमेव तत्र तद्धितप्रत्ययः भवति इति समर्थानां प्रथमाद्वा इत्यत्र वयं पठिष्यामः, विस्तरेण पठिष्यामः। समीचीनं। तर्हि किमुच्यते? इति वक्ष्यमाणत्वात् कृतेऽपि सभावे, पुनः पङ्क्तिं पश्यन्तु आरम्भात्। समर्थानां प्रथमाद्वा इति सूत्रेण परिनिष्ठितादेव तद्धितोत्पत्तेर्वक्ष्यमाणत्वात् कृतेऽपि सभावे एकदेशविकृतन्यायेन एकदेशविकृतमनन्यवत् इति वयम् एतं न्यायमपि पूर्वं बहुधा पठितवन्तः स्मः। जरायाः जरसन्न्यतरस्याम् इत्यत्र वा भवतु अन्यत्र वा भवतु, तस्य निदर्शनमपि अस्माभिः असकृत् श्रुतं। छिन्नपुच्छेषुनि श्वत्वव्यवहारस्तु भवत्येव इत्यादिवत्। तर्हि अत्र किं विवक्षितं पश्यामः। कृतेऽपि सभावे नाम समानशब्दस्य स इति भावः क्रियते। समीचीनं। तर्हि सभावे कृते सति तत्र किमायातं सतीर्थ इति खलु आगच्छति। सतीर्थ इत्यपि समानतीर्थ इति वदेव वर्तते। कुतः? एकदेशविकृतम् अनन्यवत् नाम समानतीर्थ इत्यस्य एकदेशः कः? समान इत्याख्यः एकदेशः यदि विकृतः, तस्मिन् कथं विकृतिः अधुना आगता वर्तते? नाम सः समान इति रूपेण पूर्वमासीत्, अधुना स इति रूपेण तत्र लब्धः वर्तते। अतः एतादृशविकृतौ सत्यामपि समानतीर्थ इति वदेव तद्वर्तते। यथा छिन्नपुच्छेषुनि श्वत्वव्यवहारः इत्यादि निदर्शनानि अस्माभिः पूर्वं पठ्यन्ते तद्वत्। समीचीनं। कुतः इदमुच्यमानम् अस्ति तत् पश्यन्तु। एकदेशविकृतन्यायेन भूतपूर्वगत्या वा नाम भूतपूर्वगतिः अपि क्वचित् शास्त्रे आश्रीयते। भूतपूर्वगतिम् आश्रित्यापि अस्माभिः बहुविधानि व्याख्यानानि पूर्वं श्रुतानि वर्तन्ते। अत्र भूतपूर्वगतिः का वर्तते? नाम सभावात् प्राक्तनगतिः या वर्तते तां गतिं वा आश्रित्य, सभावानन्तरमपि तां गतिं वा आश्रित्य सः अत्र सा विवक्षा वर्तते व्याख्यातुः। भूतपूर्वगत्या वा समानतीर्थशब्दसत्त्वात् नाम समानतीर्थशब्दः तत्र भवत्येव। अतः सभावं कृत्वा अन्तरङ्गत्वात् सभावम् आदौ कृत्वा भवन्तः पश्चात् अधुना सतीर्थ इति शब्दः वर्तते, समानतीर्थ इति शब्दः नास्ति। अतः समानतीर्थे वासि इत्यनेन यप्रत्ययः कर्तुं न शक्यते, यतः समानतीर्थ इति शब्दः एव तदर्थम् अपेक्षितः। सतीर्थ इति शब्दः तत्र स्वीकर्तुं न शक्यः इति यदि कथयन्ति तर्हि तत्र उपायद्वयम् उक्तम्। एकदेशविकृतमनन्यवत् अथवा भूतपूर्वगतिम् आश्रित्य वा तत्र तीर्थशब्दः एव तत्र वर्तते इत्येव चिन्तनीयम्। कथयति अतः यप्रत्ययपरकत्वं समानशब्दस्य कथम् इत्यतः आहा नाम यप्रत्ययपरकत्वं नाम अस्तु एतत् सर्वं भवता उक्तं, परन्तु यप्रत्ययपरकत्वं कथं? नाम समानशब्दः यः वर्तते तस्मात् शब्दात् परतः यप्रत्ययः कथं भवेत्? नाम अतः किमः विवक्षिते इति उपरि उक्तं नाम यादौ प्रत्यये विवक्षिते इत्युक्तं। तत्र निमित्तसप्तमी नोच्यते। नाम ये इति दृष्ट्वा अत्र तस्मिन् इति निर्दिष्टे परिभाषा या वर्तते सा परिभाषा तत्र सूत्रस्य ये इत्यस्मिन् अंशे अपि उपतिष्ठते इति तु न शङ्कनीयम्। समीचीनं। तत्र तु एतादृशः अर्थः अस्माकं कृते अपेक्षितः भवति। यादौ प्रत्यये विवक्षिते इति नाम यादौ प्रत्यये विवक्षिते सति इति एतादृशे अर्थे नाम तत्र एतादृशः अर्थः सतिसप्तम्या लब्धुं शक्यः। अतः तत्र
समानशब्दात् य इति प्रत्ययः परतः नास्ति ये इति सप्तमी श्रवणात् इति एतादृशः तु तत्र एतादृशी शङ्का न क्रियते। अतः तत्र यकारादौ प्रत्यये विवक्षिते इति एवं रीत्या सूत्रार्थः क्रियते व्याख्यानात्। अस्तु, अग्रे कथयति। सतीर्थ्य इति अग्रे कथयति समाने तीर्थे वासी इत्यर्थः। तत्र सामीप्ये सप्तमी क्व समाने तीर्थे इत्यत्र समानशब्दस्य समानशब्दस्त्वेकपर्यायः एकपर्याये अत्र समानशब्दः तत्र प्रयुज्यते इत्यर्थः। समीचीनं। तत्र अग्रे किं कथयति। तीर्थशब्दः गुरौ। तीर्थशब्दः गुरौ नाम गुरोः अर्थे अथवा विद्यास्थानार्थे गुरुकुलाद्यर्थे वा तीर्थशब्दः उपयुज्यते। तदाह एकगुरुकु इति सतीर्थ इति शब्दस्य अर्थं मूले उक्तवान् खलु। एकगुरुक इति नाम एकः समानः अर्थात् एकः गुरुः यस्य सः एकगुरुकः। बहुव्रीहिः भवति, समासान्तः कप् प्रत्ययः भवति। अग्रे कथयति तद्धितार्थे समासप्रवृत्तये तद्धितं दर्शयति। नाम तद्धितार्थे अत्र समासः भवति इति यथा अस्माभिः तद्धितार्थोत्तरपदसमाहारे च इत्यत्र पौर्वशालः इत्यादीनि रूपाणि साधितानि, तद्वदत्र नाम तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासस्य प्रवृत्तिः भवतु। एतदर्थं तद्धितप्रत्ययं दर्शयति। किं समानेति उपरि पश्यन्तु। समानतीर्थे वासी इति यत् प्रत्ययः यतः य अवशिष्यते इति मूले उक्तं खलु इति। तेन यत् इति प्रत्ययः भवति इत्यर्थः। तर्हि रूपसिद्धिं कुर्मः एकवारं। यद्यपि जाता एव अस्ति तथापि क्रमेण कुर्मः। तर्हि तत्र समाने तीर्थे भवः अथवा समानं तीर्थम् आदौ एतावदेव विग्रहः तत्र स्थापनीयः। तत्र समानं तीर्थम् इत्यवस्थायाम् आदौ समानतीर्थ अनयोः एव समासः कर्तव्यः। समानं चैतत् तीर्थञ्च इत्यपि कर्तुं शक्यते। तथा चेत् कर्मधारयः अत्र वक्तव्यः। विशेष्यं विशेषेण बहुलम् अथवा पूर्वसदृशसमोनार्थ नैव तत्र समानशब्दः न पठितः। सामान्येन कर्मधारयः वक्तुं शक्यते विशेष्यविशेषणभावे लब्धे। समासः प्रातिपदिकसंज्ञा सुबुलुक् समानतीर्थ इति लभ्यते। समानतीर्थ इत्यवस्थायां तीर्थे ये इत्यनेन सूत्रेण समानशब्दस्य स्थाने स आदेशः सतीर्थ इति। सतीर्थ इत्यवस्थायां ततः अत्र समानतीर्थे वासी इत्यनेन सूत्रेण यत् इति प्रत्ययः सतीर्थ य इत्यवस्थायां तत्र भत्वात् यस्येति च इत्यनेन सतीर्थ इत्यत्र विद्यमानस्य अकारस्य लोपः भवति। अतः सतीर्थ्य इति सूत्रं तत्र भवति। ततः सतीर्थ्य इति शब्दात् तदेव सुप्रत्ययः सस्य रुत्विसर्गे सति सतीर्थ्यः इति पदं सिद्ध्यति। अग्रे किं कथयति व्याख्याता तत् पश्यामः। निपानागमयोः तीर्थं ऋषिजुष्टजले गुरौ इत्यमरः। एते अर्थाः वर्तन्ते। निपानागमौ ऋषिजुष्टस्थले ऋषिणा जुष्टं स्थलं यत् तत् स्थलमपि तीर्थ इत्युच्यते इति कोशे तत्र अर्थाः उक्ताः वर्तन्ते। ते स्पष्टीकृताः व्याख्यात्रा इति। एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयं
अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति विभाषोदरे इति। तत्र पदच्छेदः विभाषा। न वेति विभाषा स्मरन्ति भवन्तः। विभाषा नाम का? अस्तु। उदरे इति अपरं पदं। विभाषा इति प्रथमान्तं पदम्, उदरे इति सप्तम्यन्तं पदम्। उदरे इति शब्दस्य सप्तमी विभक्तेः एकवचने भवति। तत्र तीर्थे ये इत्यस्मात् सूत्रात् ये इत्यनुवर्तते। समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इत्यस्मात् सूत्रात् समानस्य इति अनुवर्तते। सहे साडस्सः इत्यस्मात् सूत्रात् सः इत्यनुवर्तते। अलूत्तरपदे इत्यस्मात् उत्तरपदे इत्यस्य च अधिकारः अस्ति। समीचीनम्। अतः सूत्रार्थः कर्तव्यः वर्तते। मूले पश्यन्तु, सूत्रार्थः कृतः वा? आम्। यादौ प्रत्यये विवक्षिते इत्येव पूर्णतया नोक्तः। पूर्णतया व्याख्याता कथयन् स्यात्, कथयन् अस्ति एव। पश्यन्तु, उदरशब्दे परे, नाम उदरशब्दः यदा परतः भवति तदा समानस्य स्वभावः विकल्पेन भवति। समीचीनम्। कदा? तदर्थं मूले पश्यन्तु, यादौ प्रत्यये विवक्षिते इति। नाम यथा अस्माभिः ये इत्यस्य अर्थः गतसूत्रे कृतः, तादृश एव अर्थः अत्रापि ये इत्यस्य कर्तव्यः। नाम यकारादौ प्रत्यये विवक्षिते सति उदर इति उत्तरपदं यदा परतः भवति तदा समानशब्दस्य स्थाने स इति आदेशः भवति इति सूत्रस्य अर्थः। समीचीनम्। अग्रे इत्येवेति नाम अनुवर्तते एव इत्यर्थः। ताः च अनुवृत्तयः अस्माभिः दृष्टाः एव। समीचीनम्। अस्तु, व्याख्यात्रा उदाहरणचर्चा न कृता वर्तते। वयं तु उदाहरणानि साधयामः। तत्र उदाहरणद्वयं साधनीयं। सोदर्यः समानोदर्यः इति। आदौ समानम् उदरम् इति कर्मधारयेण समानोदर इति साधनीयं। समीचीनं। विशेषणं विशेषेण बहुलम् इति वा। अस्तु, ततः समान उदर इत्यवस्थायां तत्र एकं सूत्रं समानोदरे शैत ओचोदात्तः इत्यस्मिन् अर्थे तत्र नाम समानोदरे वसति एतादृशः तत्र अर्थः आहत्य लभ्यते। एतादृशे अर्थे एकं सूत्रम् अस्ति, सोदराद्यः इत्यस्मात् सूत्रात् यप्रत्ययः क्रियते। एवं खलु? तर्हि तत्र आदौ प्रयोगः अस्माभिः साधनीयः कः? सोदर्यः इति खलु प्रयोगः साधनीयः। तर्हि सोदर्यः अत्र केन सूत्रेण? सोदराद्यः इति एकं सूत्रम्। चतुर्थाध्यायस्य चतुर्थपादस्य नवाधिकशततमं सूत्रं तद्भवति। तेन यप्रत्ययः, अतः समानोदर य। ततः अस्माभिः सूत्रं यत् पठितं विभाषोदरे इत्यनेन विकल्पेन तत्र समानशब्दस्य स्थाने स इति आदेशः। एवं खलु? तर्हि सोदर य अथवा अन्तरङ्गत्वात् आदौ स इति आदेशः कर्तव्यः। तर्हि उदरशब्दपरतः आदौ स इति आदेशमेव कुर्मः। तर्हि स उदर सोदर इति सिद्ध्यति।
तदनन्तरं सोदराद्यः इत्यनेन सूत्रेण य इति प्रत्ययः क्रियते। सोदर य पूर्ववत् भत्वात् सोदर इति शब्दस्य रेफोत्तरवर्तिनः अकारस्य लोपः। सोदर य मेलनेन सोदर्या इति रूपं सिद्धं भवति। सोदर्य इत्यस्मात् सुप्रत्ययः सस्य विसर्गे सति सोदर्यः इति रूपं सिद्ध्यति। समीचीनं। यस्मिन् तु पक्षे समानशब्दस्य स्थाने स इति आदेशः न भवति, केन विभाषोदरे इति, तस्मिन् पक्षे तु तत्र समानोदर्यः इति रूपं। समानोदर्यः इत्यत्र यत् प्रत्ययः, सोदर्यः इत्यत्र य प्रत्ययः, केन सोदराद्यः इत्यनेन। समानोदर्यः इत्यत्र यत् इति प्रत्ययः, एकः तित् अपरः तित् न। तित् करणे तत्र प्रयोजनं स्वरे विशेषः भवति। तित् स्वरितम् इत्यादयः विशेषाः स्वरप्रकरणे ज्ञास्यन्ते। समीचीनम्। एवं तर्हि तत्र समानोदर्यः इति यद् अस्ति खलु, तत्र तदेव समानोदरे शयित ओचोदात्तः, नाम समानोदरे यः शयितः, तत्र तेन सूत्रेण यत् इति प्रत्ययः भवति। अतः समानोदर य, अन्या प्रक्रिया पूर्ववत् समानोदर्य भत्वात् अकारलोपः समानोदर्य इति रूपं सिद्ध्यति। सु सस्य ऋत्विसर्गे सति समानोदर्यः इति रूपं सिद्ध्यति। एवञ्च एतद्रूपद्वयम् एतस्य सूत्रस्य उदाहरणत्वेन भवति। विभाषोदरे इति रूपद्वयं कुतः लभ्यते? यतः विभाषा अर्थात् विकल्पेन तत्र समान इति शब्दस्य स्थाने स इति आदेशः क्रियते। अतः एवं रीत्या तत्र प्रयोगद्वयं लभ्यते। अस्तु, इति एतावान् विशेषः एव अस्मिन् सूत्रे। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति दृग्दृशवतुषु इति। साक्षात् अष्टाध्याय्याम् अग्रिममेव सूत्रं वर्तते। क्रमशः इमानि सूत्राणि उच्यमानानि सन्ति। तीर्थे ये विभाषोदरे दृग्दृशवतुषु इत्यादीनि, एवं खलु। तर्हि तत्र पदपरिचयं प्राप्नुमः। दृग्दृशवतुषु इत्यत्र एकमेव पदं वर्तते, सप्तम्यन्तं पदं, सप्तमी विभक्तेः बहुवचनान्तम् इदं। तत्र इतरेतरयोगद्वन्द्वः वर्तते। दृक् च दृश च वतु च। दृक् च दृशश्च, एवं तत्र विग्रहः वक्तव्यः। वतुश्च दृग्दृशवतवः तेषु, दृग्दृशवतुषु, एवं रीत्या अत्र व्याख्यातव्यम्। अत्रापि अनुवर्तनं विचारं पश्यामः। तदेव समानस्य छन्दस्य इत्यादिसूत्रात् समानस्य इत्यनुवर्तते। सहे साडस्सः इत्यस्मात् सः इत्यनुवर्तते। उत्तरपदे इत्यस्य तु अधिकारः अस्ति एव। सहे साडः सः इति न, सहस्य सस्संज्ञायां, गतसूत्रेऽपि तत् परिष्कुर्वन्तु। सहस्य सस्संज्ञायाम् इत्यस्मात् सः इति अनुवर्तते। तदस्माभिः पठितमासीत् खलु सूत्रम्, अतः तस्मात् एतस्य अनुवर्तनम् इत्यर्थः। सहे साडस्सः इति तु अन्यत्र प्रकरणे वर्तते, षत्वप्रकरणे। अस्तु, तर्हि सूत्रार्थं प्रति अस्माभिः प्रवेष्टव्यम्। मूले सूत्रार्थः नोक्तः। व्याख्याता कथयन्नस्ति। किं कथयति? समानस्य स इति शेषः, नाम दृक् दृश वतु एते त्रयः अथवा एतेषु क्रमशः कश्चन
उत्तरपदत्वेन भवति, नाम उत्तरपदत्वेन एते अपेक्षिताः, तदा समानशब्दस्य स्थाने स इति अयम् आदेशः भवति। समीचीनं। विकल्पस्तु निवृत्तः। विभाषोदरे इति नाम उदर शब्दसम्बन्धे एव विकल्पः आसीत्। रूपद्वयं साधनीयं। किं? सदृक् सदृश इति। तत्र किं कथयति? समानः दृश्यते इत्यर्थे, नाम सदृक् अथवा सदृशः इति रूपद्वयं साधनीयमस्ति आदौ। तत्र सदृक् आदौ वक्ष्यते, तदनन्तरं सदृशः इति वक्ष्यते। तत्र किमुच्यते? समानः दृश्यते इत्यस्मिन् अर्थे अग्रे कथयति व्याख्याता, समानान्ययोश्च इत्यनेन समानान्ययोश्च इति दृशेः क्विन् कैञ्च इति वार्तिकमेकं भवति। समानान्ययोश्चेति वक्तव्यम् इति तेन वार्तिकेन, तद्वार्तिकम् अग्रे पठिष्यते। दृशेः क्विन् कैञ्च, वार्तिकस्य अर्थम् अत्र अवधानेन अवगच्छन्तु। यतः रूपसिद्ध्यर्थं नाम सदृक् सदृशः इति एतत् प्रयोगद्वयम् अस्माभिः प्रायशः स्वकीयव्यवहारे व्यवह्रियते। अतः अनयोः रूपसिद्धिः तत्र या कर्तव्या वर्तते, तदर्थं समानान्ययोश्च समान अन्ययोश्च इति वार्तिकस्य सम्यक्तया अर्थावगमनस्य अपेक्षा वर्तते। तेन वार्तिकेन किं क्रियते नाम समान अपि च अन्य इति आभ्यां शब्दाभ्यां परतः यः दृश् इति धातुः भवति, तस्मात् दृश् इति धातोः कर्तरि वा कर्मणि वा, कर्तरि एव यतः कृतप्रत्ययः अस्ति, सः कः? क्विन् अपि च कैन्। दृश् इति धातोः क्विन् इति प्रत्ययः कैञ्च इति प्रत्ययः भवति। समीचीनं। क्विन् प्रत्ययान्ततया वयं सदृक् इति रूपं साधयिष्यामः। समीचीनं। कैन् इति प्रत्ययान्ततया वयं सदृशः इति रूपं साधयामः इति स्मर्तव्यं। समीचीनम्। तर्हि अत्र सदृक् इति रूपस्य आदौ सिद्धिं कुर्मः। समानम् आत्मानं पश्यति। पश्यति इति अर्थः कुतः विग्रहे स्वीक्रियते? तदृश धातुः तत्र दर्शनाद्यर्थे भवति। दृशिर प्रेक्षणे इति धातुः। ईक्षणं प्रेक्षणं, प्रेक्षणं नाम दर्शनम्। अस्तु, तर्हि तत्र समान उपपदपूर्वकत्वात् अथवा समान अम् इति पूर्वकत्वात् दृशधातोः तत्र कः प्रत्ययः? क्विन् इति प्रत्ययः। केन? समानान्ययोश्च इत्यनेन वार्तिकेन। का स्थितिः जायते? समान दृश क्विन्। समीचीनं। तत्र समान दृश क्विन् इत्यवस्थायाम् अस्माकं क्विन् यः वर्तते तस्य सर्वलोपः भवति। ककारस्य इति संज्ञा लशक्वतद्धिते, नकारस्य इति संज्ञा तत्र हलन्त्यम् इत्यनेन, इकारः तत्र उच्चारणार्थः, अवशिष्टः व इति तस्य वेरप्रुक्तस्य इत्यनेन सूत्रेण लोपः भवति। एवं खलु? अतः का स्थितिः लभ्यते? समान अम्
समानम् आत्मानं पश्यति इति खलु विग्रहः कृतः। तर्हि समान अम् दृश क्विनस्तु लोपः दृश इति, ततः उपपदसमासः उपपदमतिं, तदनन्तरं प्रातिपदिकसंज्ञा सुबुलुक् समान दृश इति लभ्यते। समान दृश इत्यवस्थायां तत्र अस्माभिः सूत्रं यत् पठ्यमानं वर्तते किं दृग्दृशवतुषु, तत्र दृश् इति शब्दे परतः पूर्वं धातुः आसीत् परन्तु क्विन् प्रत्ययान्ततया शब्दत्वं तस्य सम्पन्नम्। अतः दृश् इति शब्दे परतः समानशब्दस्य स इति आदेशः समीचीनं। तर्हि स दृश् इति लब्धं। दृश् इति हलन्तं शकारान्तं। सदृश् इत्यवस्थायां यः शकारः वर्तते तस्य व्रश्च भ्रश्च सृज मृज व्रश्च भ्रस्ज सृज मृज यजराजभ्राजच्छशांशः इत्यनेन सूत्रेण ष इति आदेशः भवति समीचीनम्। अतः तत्र समानदृश इत्यवस्थायां स इति आदेशः कृतः खलु, सदृश इति लब्धम्। तदनन्तरम् अत्र ष इति आदेशः कृतः खलु शकारस्य स्थाने, का स्थितिः लब्धा सदृश् इति। सदृश् इति षकारान्तः खलु समीचीनं, नाम मूर्धन्यषकारान्तः। तदनन्तरं तत्र तस्य जष्ट्वेन डः भवति, तत्र झलाञ्जषोन्ते इत्येन ड वर्णः तत्र आगच्छति साम्यात्, स्थानसाम्यात्। अतः सदृड् इति आयाति। सदृड् इत्यत्र तत्र क्विन् प्रत्ययस्य कुः इत्यनेन सूत्रेण कुत्वं भवति। अतः कुत्वे सति तत्र गकारः लभ्यते, सदृग् इति आयाति। सदृग् इत्यवस्थायां तत्र विकल्पेन चर्त्वं यदा कुर्मः तदा ककारः पक्षे चर्त्वेन ककारः लभ्यते, अपि च गकारोऽपि भवति। अतः सदृग् इति रूपद्वयं भवितुम् अर्हति इति प्रथमं रूपं साधितम् अस्माभिः सदृक् इति, अथवा विकल्पेन अत्र नोक्तं तदस्माभिः अवगन्तव्यं सदृग् इति अपि रूपं भवितुम् अर्हति समीचीनं। ततः द्वितीयं रूपं साधनीयमस्ति सदृशः इति। तत्रापि पूर्ववदेव समग्रापि प्रक्रिया अस्माभिः साधनीया। तदेव समानम् आत्मानं पश्यति अथवा समानः दृश्यते इत्यादिषु अर्थेषु तत्र समान इति उपपदे सति दृशधातोः एतेन वार्तिकेन केन समानान्ययोश्च इत्यनेन वार्तिकेन तत्र कञ् इति प्रत्ययः। कः प्रत्ययः? कञ्। कञः अ अवशिष्यते। ककारस्य इतसंज्ञा भवति लषक्व तद्धिते, ञकारस्यापि इतसंज्ञा भवति, अवशिष्टं किम्? अ इति। अतः का स्थितिः जायते? समान दृश् अ। समान इत्यस्य स्थाने स इति आदेशः केन? अत्र यत् सूत्रम् अस्माभिः पठ्यमानं वर्तते दृग्दृशवतुषु इत्यनेन का स्थितिः जायते? स दृश् अ मेलनेन सदृश इति लभ्यते। ततः तस्य स्थाने ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सदृशः इति रूपं सिद्धं भवति समीचीनम्। एवं तर्हि अत्र विकल्पेन रूपद्वयम् अस्माभिः दृष्टं। नैव विकल्पः नास्ति, परन्तु क्विन् प्रत्ययपक्षे सदृक् इति दृष्टम्, अपि च कञ् प्रत्ययपक्षे सदृशः इति रूपं दृष्टम्, इति रूपद्वयम् अस्माभिः साधितम्। अतः सदृक् इत्यस्य यः अर्थः स एव अर्थः वस्तुतः सदृशः इत्यस्य अपि। एकत्र क्विन् प्रत्ययः लुप्यते, अपरत्र तु कञ् इत्यस्य अकारः अवशिष्यते एव, अर्थस्तु समानः।
एवं किल। तर्हि सदृश इत्यस्य स्त्रीलिङ्गे किं भवेत्? टिड्ढाणय द्वये सजदग्नयि मात्रचित्तय पठक् ठञ् कैं कैम् इति प्रत्ययः कृतः खलु। अतः कञ् दत्वा तत्र स्त्रीत्वविवक्षायां ङीप् स्यात् सदृशी इति। अतः तत्र अवधानं कर्तव्यम्। क्विन् प्रत्ययान्तस्य तु सदृक् इत्येव स्यात् स्त्रीलिङ्गे अपि, अथवा विशिष्टा व्यवस्था यदि अस्ति तर्हि तदर्थं शब्दाधिकारः द्रष्टव्यः भवतु नाम इति रूपद्वयं साधितम्। इदानीम् अग्रे वार्तिकम् अस्ति। सदृक्षः इत्यपि विशिष्टः कश्चन प्रयोगः अस्माभिः साधनीयः अस्ति। किं कथयति? दृक्षे चेति वक्तव्यम् इत्यस्ति वार्तिकम्। तेन वार्तिकेन किमुच्यते? वार्तिकस्य पदच्छेदं पश्यन्तु। दृक्षे इति सप्तम्यन्तं पदं भवति। दृक्ष इत्यस्य शब्दस्य चेति च इति अव्ययपदम्, इति इत्यपि अव्ययपदं, वक्तव्यम् इति प्रथमान्तम्। एवं खलु। नाम दृक्ष इति शब्दः व्याख्याता किमपि कथयन्नस्ति, पश्यामः। दृक्षे चेति नाम समानस्य सत्वम् इति शेषः। नाम दृक्ष इति शब्दः यदा परतः भवति, सूत्रे तु एतावता के उक्ताः? दृग्दृशवतुषु, नाम दृग्दृशवतुषु परेषु एव इदं भवति। परन्तु तत्र दृक्षशब्दे परतः अपि एषा व्यवस्था ज्ञातव्या इति उक्तं। नाम समानशब्दस्य स्थाने स इति आदेशः भवति। अतः सदृक्षः इति रूपम् अस्माभिः वर्तते साधनीयम्। समीचीनम्। तर्हि सदृक्ष इत्यत्रापि समानम् आत्मानं पश्यति इति, अथवा समानः दृश्यते इति एतादृशो वा विग्रहः तत्र स्थापनीयः। समान इति उपपदे समान अम् इति उपपदे सति, अथवा तदेव समान इति पूर्वपदत्वे सति तत्र दृश धातोः एकं वार्तिकम् अस्माभिः अग्रे पठिष्यते तद्धितेषु कृदन्तेषु। तद्वार्तिकं क्सोऽपि वाच्यः इति वार्तिकम्। अत्र क्सोऽपि वाच्यः अपि च गतसूत्रे समानान्ययोश्चेति वक्तव्यम् इति च वार्तिकं तद्धितेषु पठिष्यते। अतः तत्र अवधानं कर्तव्यं। तद्धितेषु पुनः एते विषयाः आवृत्ताः भविष्यन्ति, स्मृताः भविष्यन्ति, यदा वयं तत्र क्विन् प्रत्ययं, कैं प्रत्ययम् अथवा अत्र क्स प्रत्ययं पठिष्यामः। आम्, तर्हि क्सोऽपि वाच्यः इति एकं वार्तिकं यदग्रे पठिष्यते, तेन वार्तिकेन क्स इति प्रत्ययः का स्थितिः जायते? समान दृश क्स, क्स इत्यस्य स अवशिष्यते, ककारस्य इत संज्ञा भवति लशक्वतद्धिते। अतः समान दृश स, समान दृश स इत्यवस्थायां तत्र अस्माकं यद्वार्तिकम् अधुनैव पठितं मूले किं दृक्षे चेति वक्तव्यं। दृक्ष शब्दे परतः, यतः दृक्ष शब्दः सिद्धः वर्तते खलु अधुना क्स प्रत्ययं विधाय, एवं खलु। क्स ततः अग्रिमा का प्रक्रिया वर्तते? दृश क्स, दृश क्स इत्यत्र स अवशिष्टः, दृश स। ततः व्रश्च बृहश्च सृजमृज यजराजभ्राजच्छशांशः इत्यनेन सूत्रेण दृश इत्यस्य शकारस्य ष इति आदेशः का स्थितिः जाता? दृश स, दृश स इत्यवस्थायाम् एकं सूत्रं षढोः कस्सि इति तेन सूत्रेण सकारे परतः, सी इति तत्र सप्तमी वर्तते, सकारे परतः सः सकारः कस्य अस्ति? अत्र क्स इत्यस्य वर्तते। अतः तस्मिन् सकारे परतः षकारस्य तत्र ककारादेशः भवति, एवं खलु। अतः का स्थितिः जायते? समान दृक् स, समान दृक् स इत्यवस्थायां तत्र आदेशप्रत्यययोः इत्यनेन सूत्रेण सकारस्य स्थाने षत्वं भवति। समान दृक् ष
कषयोः संयोगे क्ष इति भवति वयं जानीमः। अतः समानदृक्ष इति लभ्यते। अधुना दृक्षे परतः दृक्षे चेति वक्तव्यम् इत्यनेन सूत्रेण समानशब्दस्य स्थाने स इति आदेशः भवति। अतः स दृक्ष सदृक्ष पुनः सु सस्य रूपे विसर्गे सति सदृक्षः इति प्रयोगः सिद्ध्यति। समीचीनम्। एवं रीत्या सदृक्षः इति साधनीयम्। अस्तु, दृक्षे चेति वक्तव्यम् इत्यस्यापि तत्र सिद्धिः दृष्टा अस्माभिः। एवञ्च समाने एव अर्थे नाम सदृशे एव अर्थे रूपत्रयम् अस्माभिः साधितम्। अत्र किं सदृक् सदृशः सदृक्षः इति। सदृक्ष इत्यस्य स्त्रियां किं रूपं स्यात्? टिड्ढण इत्यादि विषयः तु अत्र नास्ति। कित्वादपि विशिष्य तत्र स्त्रीत्वं किदन्तात् स्त्रीप्रत्ययः विशिष्य न दृश्यते। अतः सदृक्षा इति वक्तव्यम् इति मम भाति। सदृक्षस्य पत्नी यदि काचित् तर्हि सा तु सदृक्षी इति तत्र पुंयोगादाख्यायाम् इति किमपि वक्तव्यम्। अस्तु, अग्रे व्याख्याता किं कथयति? वतुरुत्तरार्थ इति तत्र मूले उक्तं वतुरुत्तरार्थः नाम वतु इति शब्दः यः वतु इति यद् अत्र पठितं वर्तते तद् उत्तरार्थं वर्तते इत्यर्थः, नाम अग्रिमसूत्रार्थं वर्तते इत्यर्थः। पश्यन्तु, 89तमं सूत्रं वर्तते दृग्दृशवतुषु। ततः अग्रिमं साक्षात् सूत्रं भवति इदं किमोरीष्की इति। तत्र तत्सूत्रार्थं वा इदं किमोरीष्की किमुच्यते? दृग्दृशवतुषु इदम् इष तद् उत्तरसूत्रे तस्य अपेक्षा वर्तते। कस्य? वतुः इत्यस्य उत्तरसूत्रे अपेक्षा वर्तते। अत्रैव तस्य परिगणनं कृतं। समीचीनं। नाम वतु परतः अपि समान इत्यस्य स इति आदेशः भवति इति। यतः तत्र इदं किमोरीष्की इति यत् अग्रिमं सूत्रं वर्तते तेन सूत्रेण समान इति आदेशः न उच्यते। तेन भिन्नः एव विधिः अथवा भिन्नम् एव किमपि विधानं वक्ष्यते। अतः तत्र उत्तरसूत्रे इतः एव वतुः इत्यस्यापि अनुवर्तनं गच्छतु। तदर्थं तत्र अत्रैव वतुः इति पठितः। यद्यपि उत्तरसूत्रं पठित्वैव ज्ञास्यते तस्य कार्यं किं वर्तते, तत्र किमर्थं वतु इति शब्दः अपेक्षितः, किं वतु इति परतः समानस्य स इति भावः अपेक्षितः वा अथवा भिन्नमेव कार्यं किमपि अपेक्षितम् इति तु सर्वमपि भवतां बुद्धौ यदि उत्पद्यमानं स्यात् जिज्ञासाजालं, तर्हि तत्तु तस्य स्पष्टता तु अग्रिमे सूत्रे एव भविष्यति। सद्यः अत्र ग्रन्थकारः यथा वदन्नस्ति तथा गच्छामः। किं वदन्नस्ति नाम वतुः इति अत्र अग्रिमे सूत्रे तस्य अपेक्षा वर्तते। अतः अग्रिमे सूत्रे तत्र तस्य अपेक्षानुसारं तत्रैव विषयः स्पष्टीकरिष्यते। यद्यपि तत्र वतु इति परतः यद् उदाहरणं भवति तद् उदाहरणं वयम् अग्रे एव द्रक्ष्यामः। वतुप्रत्ययविधायकं यद्यपि सूत्रं तद्धितेषु पठिष्यते। किं यत्तदेतेभ्यः परिमाणे वतुः समानशब्दात् परतः वतुप् प्रत्ययः न सम्भवति। एवं खलु? यथा वतुप् प्रत्ययः केभ्यः विहितः? यत्तदेतेभ्यः परिमाणे वतुप् एतेभ्यः नाम यद् इति दकारान्तात्, तद् इति दकारान्तात्, एतद् इति दकारान्तात्, एतस्मादेव तत्र वतुप् प्रत्ययः विहितः। रूपाणि कानि भवन्ति? यावान्, यद् इत्यस्मात् यावान्, तद् इत्यस्मात् तावान्, एतद् इत्यस्मात् एतावान् इत्यादीनि रूपाणि भवन्ति। अतः तत्र
प्रयोजनम् अग्रे स्पष्टीभविष्यति। नाम अत्र किमर्थं वतु इति पठितं। समीचीनम्। अस्तु, सद्यः वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमस्य सूत्रस्य आरम्भं कुर्मः। व्याख्याता किमपि कथयति। वतुरुत्तरार्थः कथयन्नेव अस्ति खलु। यत्तदेतेभ्यः परिमाणे वतुपः समानशब्दात् असम्भवात् इति भावः। नाम अत्र वतुप् इत्यस्य प्रत्ययः नास्ति। वतुप् इत्यस्य वतु यः अवशिष्टः, कुतः अत्र तस्य प्रयोजनं नास्ति चेत् यत्तदेतेभ्यः परिमाणे वतुप परिमाणे इत्यनेन यद् वतुप् विधीयते तस्य वतुपः समानशब्दात् असम्भवात्। नाम समानशब्दात् परतः वतुप् शब्दः न भवत्येव। अतः वतुप् शब्दे वतुप् प्रत्यये परतः समानशब्दस्य स्थाने स इति आदेशः, स इति आदेशस्य किम् उदाहरणम् इति न शङ्कनीयम् इति एषा शङ्का बुद्धौ न स्थापनीया। कुतः न स्थापनीया? यतः समानशब्दात् परतः वतुप् इति प्रत्ययः एव न भवति। तत्र तु यद् तद् एतद् एतेभ्यः एव परतः वतुप् प्रत्ययस्य तत्र विधानं कृतं भवति। समीचीनम्। अग्रे पश्यामः। सूत्रम् अस्ति इदं किमोरीष्की इति सूत्रम्। सूत्रस्य पदच्छेदं पश्यामः। इदं किमोः इति, ईष्की इति च तत्र अन्यत् पदं भवति। समीचीनम्। तत्र इदं च किं च, इदं किमौ, नाम इदं किम् इति एतौ द्वौ यौ शब्दौ स्तः तयोः प्रकृतेः अत्र निर्देशार्थम् अनुकरणं विधाय पदस्य प्रयोगः कृतः वर्तते। इदं किमोः इति। यद्यपि किं शब्दस्य कदापि किमोः इति रूपं न भवति, कयोः इत्येव भवति सर्वत्रापि। स्त्रीलिङ्गं वा नपुंसकलिङ्गं वा पुल्लिङ्गं वा, षष्ठीद्विवचने सप्तमीद्विवचने च कयोः इति इत्येव भवति। परन्तु अत्र तदेव किम् इदम् अपि च किम् इत्यनयोः द्वयोः शब्दयोः प्रकृतेः अनुकरणमात्रं विधाय एवं रीत्या निर्देशार्थं तयोः मूलप्रकृतेः एव शब्दत्वं स्वीकृत्य पदं निर्मितम् अस्ति। अयं विषयः न च भवतां नूतनः, बहुधा अस्माभिः श्रुतः पठितः च। अस्तु, तर्हि इदं च किं च, इदं किमौ, तयोः इदं किमोः इति तत्र षष्ठीविभक्तेः द्विवचनं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। अग्रे ईष्की इति अस्ति। ईष्की इति यत् पदं वर्तते तद् लुप्तप्रथमान्तं पदं वर्तते। नाम प्रथमा तत्र लुप्ता वर्तते। ईष्की नाम तत्र प्रथमाविभक्तेः द्विवचनं वर्तते इत्यर्थः। विधीयमानं प्रथमान्तम् एवं खलु। तत्र ईष्क्यौ इति वा वक्तव्यं। परन्तु द्वितीयान्ततया नोक्तं, प्रथमान्ततया एव उक्तम् इति। परन्तु प्रथमायाः तत्र लुक् अवगन्तव्यः, सुपां सुलुक् इत्यादिना। भवतु, अनुवर्तनं पश्यामः। तत्र गतसूत्रात् दृग्दृशवतुषु इति सर्वमपि अनुवर्तते। अपि च तत्र नाम अलुगुत्रपदे इत्यस्मात् उत्तरपदे इत्यस्यापि अधिकारः अस्ति एव। अतः सूत्रार्थः द्रष्टव्यः। व्याख्यात्रा सूत्रार्थविषये अथवा कश्चन विशेषः उच्यते वा? आम्, उच्यते, पदच्छेदः उच्यते। ईश्च कीच इति द्वे पदे। एषः तु पृथक्तया पदद्वयमेव स्वीकुर्वन् अस्ति। तथापि वक्तुं शक्यते, नास्ति क्लेशः। ईश्च कीच इति द्वे पदे पृथक्तया वर्तेते, नास्ति क्लेशः। अस्तु, सूत्रार्थं पश्यामः। सूत्रार्थः कथमुक्तः?
दृग्दृशवतुषु इदमः ईश् किमः की स्यात् इत्येवं सूत्रार्थः विहितः। अस्तु, एतत् सूत्रार्थपूर्वकं वयं तत्र पुनः अग्रे ईदृक् ईदृश ईदृक् कीदृश इत्यादीनां रूपाणां सिद्धिम् अग्रिमे पाठे करिष्यामः। अद्य तावत् अद्यतनपाठाय अत्रैव विरामः प्रदीयते। मुनित्रयं नमस्कृत्य तदुक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च समासाश्रयविधिप्रकरणस्य 17 पाठः एषः समाप्तिं गतः।